प्रदीरिति प्रजा पतिः आयास्वम् अश्वमनयते यत्सः देवतामार्च्छते छत्सः सपरि सह एतम् वारुणम् वारुणम् चतुष्कपालम् चतुष्कपालमपश्यते चतुष्कपालमिति चतुः कपालम् अपश्यत्तम् अन्निः निरवपते अवत्ततः ततो वै वरुणपाशादिति वरुण पाशात् उच्यत वरुणः वरुणो वै एतम् एतम् गृह्णाति यः योऽश्वम् अश्वम् प्रति गृह्णाति गृह्णाति यावतः गृह्णातीति प्रति गृह्णाति यावतोऽश्वान् अश्वान् प्रति गृह्णीयात् गृह्णीयात् तावतः गृह्णीयादिति प्रति गृह्णीयात् तावतो वारुणान् वारुणान् चतुष्कपालान् चतुष्कपालान्निः चतुष्कपालानिति चतुः कपालान् निर्वपेत् वरुणम् वरुणमेव स्वेन स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति सः एव एवैनम् एनम् वरुणपाशात् वरुणपाशान्मुञ्चति वरुणपाशादिति वरुण पाशात् मुञ्चति चतुष्कपालाः चतुः कपालान्ति चतुष्पाद चतुष्पाद्धि चतुष्पादिति चतुः पादेश्वः समृद्ध्यै समृद्ध्या एकम् समृद्ध्या इति समृद्ध्यै एकमतिरिक्त अतिरिक्तमित्यति रिक्तम् निर्वपे यमेव प्रतिग्राहि ग्राहि भवति ग्राहि प्रति ग्राहि भवति यम् वाध्येति अध्येति तस्मात् अध्येतीत्यधि एति तस्मादेव एव वरुणपाशात् वरुणपाशान्मुच्यते वरुणपाशादिति वरुण पाशात् मुच्यते यदि यद्यपर अपरम् प्रतिग्राहि प्रतिग्राहि स्यात् प्रतिग्राहीति प्रतिग्राहि स्यात् शौर्यम् शौर्यमेककपालम् एककपालमनो एककपालमित्येक कपालम् अनुनिः निर्वपे वपेदमुम् अमुमेव एवादित्य आदित्य
नित्यमुच्चारं उच्चारं कुरुते चारमित्युते चारं कुरुते पहा अवभृथमित्यवभृथा वैति त्यप्सो वै अप्सित्यप स्व वै वरुणः साक्षात् साक्षादेव साक्षादिति स अक्षाद् एव वरुणम् वरुणमव अवयजते यजते पौनप्त्रियम् अपौनप्त्रियम् चलम् अपौनप्त्रियमित्यपः नप्त्रियम् चलम् पुनः नित्येत्येत्याह इत्यार्वपेत् अप्सुयोनिः अप्सुयोनिर्वै अप्सुयोनिरित्यप्सु योनिः वा अश्वः अश्वस्वा स्वामेव देवैनम् एनै योनिम् योनिम् गमयति गमयति सः येन शान्तः शान्त उपतिष्ठते इति तिष्ठते या वामिन्द्रावरुणा इन्द्रावरुणायतव्या इन्द्रावरुणा सहस्य रक्षस्या तेजस्य तनोः तनोस्तया येम इममगुंहसः गुंहसो मुञ्चत मुञ्चतय्यः यो वा इन्द्रावरुणौ इन्द्रावरुणा भग्नौ इन्द्रावरुणाविति वरुणौ श्रामः रामस्तं वामेतेन एतेन वायजे यः इन्द्रावरुणा विपात्सो इन्द्रावरुणेति वरुणा पशुषो स्मृति द्विपात् चतुष्पात्सु गोष्ठे स्मृति चतुष्पात् गोष्ठे गृहेषु इति गोष्ठे गृहेष्वप्सु अप्सोषधीषु सोषधीषु वनस्पतिषु वनस्पतिषु श्रामः रामस्तं वामेतेन एतेन वा यजेत् इन्द्रः इन्द्रो वै वा एतस्य एतस्येन्द्रियेण इन्द्रियेणाप वरुणः वरुण एन एनम् वरुण पाशेन वरुण पाशेन गृह्णाति वरुण पाशेनेति वरुण पाशेन गृह्णाति यः पाप्मना पाप्मना गृहीतः गृहीतो भवति भवति यः पाप्मना पाप्मना गृहीतः
पयस्या इन्द्रा वरुणी मित्येन्द्रा वरुणी यस्यान्नेहे निर्वपेत् वपेदिन्द्रः इन्द्र एव एवास्मिन् अस्मिन्निन्द्रियम् इन्द्रियम् दधाति दधाति वरुणः वरुण एन वरुणपाशात् वरुणपाशान् मुञ्चति वरुणपाशादिति वरुण पाशात् मुञ्चति पयस्या भवति पयः यो हि वै एतस्मात् एतस्मादपक्रामति अपक्रामत्यथा अपक्रामतीत्यप क्रामति अथैषः एष पाप्मना पाप्मना गृहीतः गृहीतो यत् यस्या भवति पयः पय एव एवास्मिन्तया दधाति दधाति पयस्यायां पुरोडाशम् पुरोडाशमवा दधाति दधात्यात्मन्वन्तम् आत्मन्वन्तमेव आत्मन्वन्तमित्यात्मन् वन्तम् एवैनम् एनम् करोति करोत्यथो अथो आयतनवन्त अथो इत्यथो आयतनवन्तमेव आयतनवन्तमित्यायतन वन्तम् एव चतुर्धा धावी चतुर्थेति चतुः ओहति दिक्षो एव प्रति प्रतिष्ठति तिष्ठति पुनः समोहति ओहति दिग्भ्यः दिग्भ्य एव इति दिग्भ्यः एवास्मै अस्मै भेषजम् भेषजम् करोति समोह्यावत्यति यथा विद्ध विद्धम् निष्कृन्दति आविद्धमित्या विद्धम् निष्कृन्दति तादृक् निष्कृन्दतीति निहि कृन्दति तादृगेव एव तत् अद्याः यो वामिन्द्रावरुणौ इन्द्रावरुणा भग्नौ इन्द्रावरुणाविन्द्रा वरुणौ भग्नौ स्वामः हस्तं ब्रह्मा दुरिष्ट्या इति दुः इष्ट्याः एवैनम् एनम् पाति पातियः यो वामिन्द्रावरुणाद्विपात्सु पशुषु द्विपात्स्विति द्विपात् पशुषस्रामः हस्तं वामेतेन एतेन वायजे इति आहैतावतीः एतावतीर्वै आपः ओषधयो वनस्पतयः वनस्पतयः प्रजाः जलाः पशवः इति प्रजाः पशव उपजीवनीयाः उपजीवनीयास्ताः उपजीवनीया इत्युप जीवनीयाः एव एवास्मै
अस्मै वरुणपाशात् वरुणपाशान् मुञ्चते वरुणपाशादिति वरुण पाशात् मुञ्चतीति मुञ्चते प्रत्नवत् प्रत्नवदिति प्रत्नवत् काव्येन्द्रम् इन्द्रं वः विश्वतः परीन्द्रम् इन्द्रं नरः नरेति नरः नः सोम विश्वतः विश्वतो रक्षा राजन् राजन्न घायतः घायत इत्यघ यतः हरिष्ये त्वावतः सखा जाते धामानि दिवि या पृथिव्या या पर्वतेषु पर्वतेष्वौषधीषु ष्वप्सो अस्त्यप्सो भिर्नः विश्वैः विश्वैः सुमनाः सुमना अहेडन् सुमना इति सोमनाः अहेडन् राजन् राजन् सोम सोम प्रति हव्या हव्यागृभाय गृभायेति गृभाय अग्निशोमा समेतसा अग्निशोमेत्यग्नि सोमा समेतसा सहूति समेतसेति सा वेदसा आहूति वनतं सहूति इति सा हूति वनतं गिरा गिर इति गिरः देवत्रा देवत्रा बभूवधुः देवत्रेति देवत्रा बभूवधुरिति बभूवधुः युवमेतानि एतानि दिवि विलोचनानि लोचनान्यग्निः अग्निश्च सोम सक्रतु सक्रतु अधत्त सक्रतु इति सा क्रतु धत्तमित्यधत्त युवर्गुं सिन्धून् सिन्धोगुं रभिषस्ते अभिषस्ते रभद्यात् अभिषस्तेरित्यभिषस्ते मद्यादग्निशोमौ अग्निशोमावमुञ्चत अग्निशोमावित्यग्नि सोमौ अमुञ्चतं गृभीतान् गृभीतानिति गृभीतान् अग्निशोमाभिमा अग्निशोमावित्यग्नि सोमौ विमागुं सोमे शृणुता वृषणा वृषणाहवम् हवमिति हवम् सोक्तानि सोक्तानि हर्यतम् सोक्तानीति सो उक्तानि हर्यतम् भवतम् भवतम् दाशुषेः दाशुषे मयः मय इति मयः अन्यम् अन्यम् दिवः मातरिष्वा च भारामच्छ्राद मच्छ्रादन्य अन्यम् परिष्येणः श्रेणो अद्रेः अद्रेरित्यद्रेः अग्निशोमा ब्रह्मणा अग्निशोमेत्यग्नि सोमा ब्रह्मणा वा वृधाना वृधानोरुञ्यज्ञाय यज्ञाय चक्रथुः चक्रथुरो लोकमिति लोकम् अग्निशोमा हविषः अग्निशोमेत्यग्नि सोमा प्रस्थितस्य प्रस्थितस्य वीतम् प्रस्थितस्येति प्रस्थ
स्थितस्य चेतकं हर्यतं हर्यतं वृषणा जुषेथामिति जुषेथा शर्माणा स्वसा शर्माणेति सो शर्माणा अवसाही स्वसेति सो अवसा भूतं भूतमथ धत्तं धत्तं यजमानाय यजमानाय संयो योरिति यो आप्यायस्व सन्ते हरिदिते जनानां त्वा गणपतिं गणपतिगुं हवामहे गणपतिमिति गणपतिं हवामहे कविं कविं कवीनामुपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजं ब्रह्मणा ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणा ब्रह्मणः ब्रह्मणस्पते श्रृण्वन्नोतिभिः ज्योतिभिः सीदा ज्योतिभिरित्युतिभिः सीदसाधना साधनमिति साधना जलेन सह विषा सह जन्मना जन्मना सह पुत्रैः पुत्रैर्वाजं वाजं भरते भरते धना धनानृभिः नृभिः देवानायः पितरम् पितरमाविवासति आविवासति श्रद्धामणाः आविवासतीत्या विवासति श्रद्धामणाः विषा श्रद्धामना इति श्रद्धामणाः विषा ब्रह्मणः ब्रह्मणस्पतिम् पतिमिति पतिम् सुष्टुभासः सुष्टुभेति सुष्टुभा ऋक्पता गणेन गणेन बलगुम्ररोज फलिग फलिगगुम्रवेण रवेणेति रवेण बृहस्पति ऋश्रिया हव्यसूदः हव्यसूदः कणिक्रदत् हव्यसूद इति हव्यसूदः कणिक्रदद्वावसति वावसति ऋत् उदारत् आजदित्याजत् मरुतो यत् यद्धा दिवः शर्मा यमायाति आयाति आदिवृषभः वृषभस्तु विष्मान् विष्मान् दाता वसूनां पुरुहूतः पुरुहूतो अर्हन् पुरुहूत इति पुरुहूतः अर्हन् नित्यर्हन् साक्षो गोत्रभित् साक्ष इति सहस्र अक्षः गोत्रभिद्वज्रबाहुः गोत्रभिदिति गोत्रभित् वज्रबाहुरस्मासु वज्रबाहुरिति वज्र बाहुः अस्मासु देवः देवो द्रविण द्रविणं दधातु धात्विति दधातु एते हर्यमन् बहवः बहवो देवयानाः देवयानाः पन्थानः देवयाना इति देवयानाः पन्थानो राजन् राजन् दिवः आचरन्ति आचरन्ति इत्याचरन्ति देभिर्नः देवा देवमहि महि
हे शर्मा यक्षसामन्नहे विपदिति द्विपदे चतुष्पदे चतुष्पदिति चतुः पदे उद्घ्नादग्रम् अग्रमङ्गिरोभिः अङ्गिरोभिर्गृह्णानः अङ्गिरोभिरित्यङ्गिरः पर्वतस्य पर्वतस्य नृगुंहितानि नृगुंहितान्यैरत् ऐरदित्यैरत् रुद्रोधागुंसि रोधागुंसि कृत्रिमानि कृत्रिमान्येषां सोमस्य सोमस्य तामये अध इन्द्रः चकारेति चकार उद्घ्नादग्रेण अग्रेण वीमाया मायमाणैः मानैर्वज्रेण वज्रेण खानि खान्यतृणत् नदीना नदीनामिति नदीना पथिभिः पथिभिर्दीर्घयाथैः पथिभिरिति पथिभिः दीर्घयाथैः सोमस्य दीर्घयाथैरिति दीर्घयाथैः सोमस्य तामदे मद इन्द्रः इन्द्रश्चकार कारेति चकार यः यज्ञे यज्ञे विद्वान् बन्धुम् बन्धुम् विश्वानि विश्वानि देवः देवो जनिमा जनिमा विभक्ति विभक्तीति विभक्ति ब्रह्म ब्रह्मणः ब्रह्मणवत् च भार भार मध्यात् मध्यान् नीचा नीचा दुच्चा दुच्चा स्वधया स्वधयाभि स्वधयेति स्वधया अभिप्रातस्थौ स्थामिति तस्थौ महान् मही मही अस्तभायत् मही इति मही अस्तभायद्वी जातः रातोद्यागुं सद्मा पार्थिवा पार्थिवं च रजः रज इति रजः अभ्यग्रम् अग्रम् बृहस्पतिः बृहस्पतिर्देवता देवता यस्य यस्य सम्राट् सम्राडिति सम्राट् उज्ज्ञाद्यः यो अग्रम् अग्रमभ्यर्थि अभ्यर्थ्योजसा अभ्यर्थीत्यभि अर्थि ओजसा बृहस्पतिम् बृहस्पतिमा विवासन्ति विवासन्ति देवाः देवा इति देवाः विनद्बलम् दर्दरीति दर्दरीति कणिक्रदत् कणिक्रदत् सुवः वरपः अपो जिगाय गायेति जिगाय देवा मनुष्याः मनुष्याः पितरः पितरस्ते अन्यतः अन्यत आसन् आसन्नसुरा रक्षागुंसि रक्षागुंसि पिशाचा पिशाचास्ते अन्यतः अन्यतस्तेषां देवानां देवानामुत यदल्पम् अल्पं लोहितं लोहितमकुर्वन् अकुर्वन् तत् रक्षागुंसि रक्षागुंसि रात्रिभिः रात्रिभिरशुभ्रन् रात्रिभिरिति रात्रिभिः शुभ्रन्ता शुद्ध
छत्ते देवा अविदुः अविदुर्यः वै नः रक्षागुंसि रक्षागुंसि वै इमां इमां नहन्ति नहन्ति ते ते रक्षागुंसि रक्षागस्युपा मन्त्रयन्त तानि तान्यब्रुवन् ब्रुवन् वरम् वरम् वृणामहे रामहै यत् असुरान् असुरान् जयाम मतत् अन्नः सह सत् सदिति ततः ततो वै देवाः असुरान् असुरान् अजयन् अजयन्ते सुरान् असुरान् जित्वा रक्षागुंसि रक्षागस्य पापामदन्तानि रक्षागुंसि रक्षागस्य नृतमकर्ता कर्तेति समन्तं समन्तं देवानमिति सम् अन्तं देवान् परि अर्यविशन् अविशन्ते देवाः ते अग्नये प्रवदे प्रवदे पुरोडाशम् प्रवद इति प्रवदे पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निरवपन् अग्नये अग्नये विबाधवते बाधवते बाधवत इति विबाधवते अग्नये प्रतीकवते प्रतीकवते यत् प्रतीकवत इति प्रतीकवते अग्नये अग्नये प्रवते वते निरवपन् प्रवत इति प्रवते निरवपन् यानि निरवपन्निति निः अवपन् यान्येव पुरस्ताद्रक्षागुंसि रक्षागस्यासन् सन्तानि तानि तेन प्राणुदन्त यत् यदग्नये ये विबाधवते बाधवते यानि बाधवत इति विबाधवते यान्येव भितः भितो रक्षागुंसि रक्षागस्यासन्न सन्तानि तानि तेन नवीय बाधन्त यत् अग्नये अग्नये प्रतीकवते प्रतीकवते यानि प्रतीकवत इति प्रतीकवते यान्येव पश्चात् पश्चाद्रक्षागुंसि रक्षागस्यासन्न सन्तानि तानि तेन पापानुदन्त ततः देवाः अभवन् अभवन् परासुराः सुरायः यो भ्रातृव्यवान् भ्रातृव्यवान् स्यात् भ्रातृव्यवानिति भ्रातृव्यवान् स्यात् सः स्पर्धमानः स्पर्धमान ष्ट्यायजेतानये अग्नये प्रवदे प्रवते पुरोडाशम् प्रवद इति प्रवते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्भवेदग्नये ते माधवत इति विबाध
वते अन्नये प्रतीकवते प्रतीकवते यत् प्रतीकवत इति प्रतीकवते यदग्नये अग्नये प्रवते प्रवते निर्वपति प्रवत इति प्रवते निर्वपति यः निर्वपतीति निर्वपति एव एवास्माते श्रेयान् श्रेयान् भ्रातृव्यः भ्रातृव्यस्तम् तेन तेन प्रणुदते यत् यदग्नये अग्नये विबाधवते विबाधवते यः विबाधवत इति विबाधवते य एव मैनेन येन सदृङ् सदृङ्ता सदृङ्गे सदृङ् तेन विबाधते बाधते यत् यदग्नये अग्नये प्रतीकवते प्रतीकवते यः प्रतीकवत इति प्रतीकवते एवास्मात् पापीयान् पापीयान्तमन्देन तेनापानुदते दुदते प्राश्रेयागुंसं श्रेयागुंसं भ्रातृव्यं भ्रातृव्यं नुदते नुदतेति अतिसदृशम् सदृशं क्रामति क्रामति न नैनम् एनम् पापीयान् पापीयानाप्नोति आप्नोति यः एव एवं विद्वान् विद्वानेतया एतयेष्ट्या यजते यत इति यजते देवासुराः संयत्ताः देवासुरा इति देव असुराः संयत्ता आसन् संयत्ता इति संयत्ता सन्ते देवाः देव अब्रुवन् अब्रुवणयः द्रोणः वीर्यावत्तमः वीर्यावत्तमस्ता वीर्यावत्तम इति वीर्यावत् तमः मनो समारभामहै समारभामः इति आरभामः इति सम् आरभामहै इति इन्द्रम् इन्द्रमब्रुवन् अब्रुवन् त्वं त्वं वै वैनः वीर्यावत्तमः वीर्यावत्तमोऽसि वीर्यावत्तम इति वीर्यावत् तमः त्वामनो समारभामहै समारभामः इति समारभामः इति सम् आरभामहै इति सः ब्रवीत् ब्रवीत् तिस्रः सोमे महिमाः तनुवः तनुव वीर्यावतीः वीर्यावती स्ताः वीर्यावतीरिति वीर्यवतीः आवृणीता वृणीताथ असुरान् असुरानभि भविष्यथ भविष्यथेति ताः वै ब्रूहि ब्रूहीति ब्रुवन् ब्रुवन्नियमगुं होमुग् होमुगिया होमुगित्यगुंहः मुग् यं विमृधा मृधेति विमृधायमिन्द्रियावती इन्द्रियापतीति इन्द्रियावतीति इन्द्रियपतीय ब्रवीत ब्रवीते इन्द्राय रायागुं होमुचे पुरोडाशम्
एकादश कपालमित्येकादश कपालम् निरवपन्निन्द्राय वै मृधायेन्द्राय इन्द्रियावते यत् इन्द्रियावत इति इन्द्रियावते यदिन्द्रायागुं होमुचे होमुचे निरवपन्न होमुच इत्यगुंहमुचे निरवपन्नगुंहसः निरवपन्नितिनिहि अवपन्न अगुंहस एव तेनामुच्यन्त यत् यदिन्द्राय इन्द्राय वै मृधाय मृधः एव तेनाघ्नतयत् यदिन्द्रायेन्द्रियावत इन्द्रियावत इति इन्द्रियवते इन्द्रियमेव त्रयस्त्रिगुंषत्कपालम् पुरोडाशम् त्रयस्त्रिगुंषत्कपालमिति त्रयस्त्रिगुंषत् कपालम् त्रयस्त्रिगुंषद् देवतास्ताः इन्द्रः आत्मन्ननो समारम्भयत भूत्यै समारम्भयतेति सम् आरम्भयत भूत्यैताम् वा देवा उत्तमामसुरैरमामित्युत् तमासुरैर्वीयन्तयः भ्रातृव्यवान् स्यात् भ्रातृव्यवान् सः स्पर्धमाण एतेन्द्राय होमुचे पुरोडाशम् अगुंहोमुच इत्यगुंहः मुचे एकादश कपालमित्येकादश कपालम् निर्वपेदिन्द्राय वै मृधायेन्द्रियावते गुंहसायावत इति इन्द्रियावते गुंहसा वै एषः गृहीतः गृहीतो यस्मात् श्रेयान् भ्रातृव्यः भ्रातृव्यो यत् यदिन्द्राय इन्द्राय गुंहोमुचे गुंहोमुचे निर्वपदे गुंहोमुच इत्यगुंहः मुचे निर्वपत्यगुंहसः निर्वपतीति निहि वपदि अगुंहस एव तेन मुच्यते मृधा वै एषोऽभिषन्नः अभिषन्नो यस्मात् अभिषन्न इत्यभि सन्नः समानेषु समाने शून्यः अन्यश्रेयान् श्रेयानुत भ्रातृव्यः भ्रातृव्यो यत् इन्द्राय इन्द्राय वै मृधाय मृधाय मृधः मृध
एवा तेना पापहरे हरेयते इन्द्रियावते इन्द्रियावत इन्द्रियम् इन्द्रियावत इति इन्द्रियावते इन्द्रियमेव देवतेन आत्मन् आत्मन् धत्ते त्रयस्त्रिगुंषत्कपालम् पुरोडाशम् त्रयस्त्रिगुंषत्कपालमिति त्रयस्त्रिगुंषत् कपालम् पुरोडाशन्निः पपति त्रयस्त्रिगुंषत् त्रयस्त्रिगुंषद्वै त्रयस्त्रिगुंषदिति त्रयः त्रिगुंषत् वै देवताः देवतास्ताः एव यजमानः समारम्भयते भूत्यै समारम्भयत इति सम् आरम्भयते भूत्यै सा वै एषा विजितिः विजितिर्नाम विजितिरिति विजितिः नामेष्टिः ष्टिर्यः य एव एवम् विद्वानेतया यजते यजत उत्तमा उत्तमामेव उत्तमामित्युत् तमा एव विजितिम् विजितिम् भ्रातृव्येण विजितिमिति विजितिम् भ्रातृव्येण विजयते यजत इति जयते देवासुराः संयत्ताः देवासुरा इति देव असुराः संयत्ता आसन् संयत्ता इति संयत्तासन् तेषां गायत्री गायत्र्योजः जो बलम् बलमिन्द्रियम् वीर्यम् वीर्यम् प्रजा पशो प्रजामिति प्रजा सङ्गृह्य सङ्गृह्यादाय सङ्गृह्येति सङ्गृह्य आदाय वक्रम्य आदाये वक्रम्या तिष्ठते वक्रम्येत्यपक्रम्या तिष्ठते मन्यन्त मन्यन्त यतरान् इयमुपावत्स्यति उपावत्स्यति ते उपावत्स्यतीत्युप आवत्स्यति त इदम् भविष्यन्ति भविष्यन्ति ते अह्वयन्त विश्वकर्मन् विश्वकर्मन्निति विश्वकर्मन्निति विश्वकर्मन् देवाः देवादाभीति असुराः वर्ततेत्युप आवर्तत देवाः एतद्यजोः अपश्यन् अपश्यन्नो जः ओजोऽसि असि सः ओजोऽसि असि बलम् बलमसि असि भ्राजः राजोऽसि असि देवानाम् विश्वमसि विश्वायोः विश्वायुः सर्वम् विश्वायति विश्व आयो सर्वमसि असि सर्वायोः सर्वायुरभिभोः सर्वायुरिति सर्व आयोः विभोरिति विभोरित्यभिभोः वा
देवा देवा बलमिन्द्रियम् वीर्यम् वीर्यम् प्रजा पशून् प्रजामिति प्रजा पशूनरुञ्जता अरुञ्जत यत् गायत्री गायत्र्यपक्रम्य अक्रम्यातिष्ठत् अपक्रम्येत्यपक्रम्य तिष्ठत् तस्मात् तस्मादेता गायत्रीति इष्टिमाहुः संवत्सरः संवत्सरो वै संवत्सर इति संवत्सरः वै गायत्री गायत्री संवत्सरः संवत्सरो वै संवत्सर इति संवत्सरः वै तत् अपक्रम्या तिष्ठत् अपक्रम्येत्यपक्रम्याष्ठद्यते एतया देवाः देवा असुराणा असुरा नामोजः बलमिन्द्रियम् वीर्यम् वीर्यम् प्रजा पशून् प्रजामिति प्रजा पशून अवृञ्जत तस्मात् एतागुंसं वर्गः वर्ग इति वर्ग इति संवर्गः इष्टिमाहुः आहुर्यः भ्रातृव्यवान् भ्रातृव्यवान् स्यात् भ्रातृव्यवान् इति भ्रातृव्यवान् स्पर्धमानः एतयेष्ट्यार्णये संवर्गाय संवर्गाय पुरोणाशम् संवर्गायेति संवर्गाय पुरोणाशमष्टाकपाल अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् श्रणमासन्नमेतेन सन्नमित्या सन्नम् एतेन यजुषाभिः एव बलम् बलमिन्द्रियम् इन्द्रियम् वीर्यम् वीर्यम् प्रजाम् पशून् प्रजामिति प्रजा पशून् भ्रातृव्यस्य वृन्दे वृन्दे भवति भवत्यात्मना आत्मना परा निधये निधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्